वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् सर्वसाधार्थशमनं जयोत्याचार्येश्वरे एवमेव त्वयाचार्यमस्मद्वैर्ज्ञानम् विदेहि शतान्नाशं विदेहि परमुच्यतेः रूपं देहि जयं देहि यशो देहि दिशो देहि सौभाग्यमारोग्यं देहि ते परं सुखं रूपं देहि जयं देहि यशो देहि वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः वै नमो नमः भवे भवे नाति भवे भवस्व माम्